छन्दसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा रोमो येषां किञ्चनाममत याते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इवागं रुद्राय तपसे कपर्दिने क्षयद्वीर यप्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम्भुस्तङ्ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधे क्षयद्वीराय नमसा विधेमते यच्छञ्च योश्च मनुरायजे पिता तदस्यामदव रुद्रप्रणीतो मानो महान्तमुतमानो अर्भकं मानवुक्षन्त मुतमान उक्षिताम् मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोके तन्नये मान आयुषिमानो गोषुमानो अश्वेश्वरेरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्रे क्षयद्वीराय सोम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रोह्यथ च नः शर्म यच्छद्विपरः